To solve any problem, all those born in Pushami star, stay focused on these four slokas. You will get health, wealth, prosperity, and experience miracles. सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूपो बृहद्रूपस्य विविष्टप्रकाशिनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः बुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुद्भास्करद्युतिः अमृतांशुद्भवो भानुशशिबिन्दुसुरेश्वरः औषधं जगतस्येतु स च धर्मपराक्रमः भूतभव्यभवन्नादः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः हरिः ओम्।